श्री गुरुभ्यो नमः। ओम तत्सत। ओम गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः श्रृण्वन्नोतिभिः सीदसादनम् श्रीमहागणपतये नमः। एकदन्तं महाकायं लंबोदरंगजाननं विघ्नविनाशकं देवं हिरंबं प्रणमम्यहम्। ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। सर्वमंगलमंगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते। सृष्टिस्थितिविनाशानं शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोस्तुते। शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्ति हरे देवि नारायणि नमोस्तुते। जयन्ती मंगलाकाली भद्रकालिकपालिनी दुर्गा शिवाक्षमाधात्री स्वाहा स्वधा नमोस्तुते। महिषग्नी महामाये चामुंडे मुंडमालिनी आयुरारोग्य विजयं देहि देवी नमोस्तुते। काली काली महाकाली कालिके पापहारिणी धर्मकाम प्रदे देवी नारायणी नमोस्तुते। अथ देवी स्तुति। व्यास उवाच तथा चिंता तुरान्वीक्ष्य सर्वान् सर्वार्थतत्त्ववित् प्राह प्रेम भरोद्भन्तान् माधव मेदिनीपति। विष्णुरुवाच किं मौनमाश्रिता यूयं ब्रुवन्तु कर्णं सुराः सदा सद्वापि यच्छ्रुत्वा यतिष्ये तन्निवारणे। देवा उचुः किमज्ञातं तव विभो त्रिषु लोकेषु वर्तते सर्वं वेद भवान् कार्यं किं पृच्छसि पुनः पुनः। त्वया पूर्वं बलिर्वद्धः शक्रो देवाधिपः कृतः वामनं वपुरस्थाय क्रन्तं त्रिभुवनं पदैः अमृतं त्वाहृतं विष्णो दैत्याश्च विनिपातितः। त्वं प्रभुः सर्वदेवानां सर्वापद्विनिवारणे। विष्णुरुवाच नाभेतव्यं सूरवरा वेद्मोपायं सुसम्मतम् नाभेतव्यं सूरवरा वेद्म्योपायं सुसम्मतम् तद्वदाय प्रवक्ष्यामि येन सौख्यं भविष्यते अवश्यं करणीयं मे भवतां हितमात्मना। बुद्ध्यावलेन चार्थेन येन केन छलेन वा उपायः खलु चत्वारः कथितास्त्वत्तदर्शिभिः। सामदयः सुहृत्स्वेव दुर्हृदेषु विशेषतः ब्रह्मणस्य वरो दत्तस्तपसारधितेन च दुर्जयत्वं च सम्प्राप्तं वरदानप्रभावतः। अजेयः सर्वभूतानां त्वष्ट्रा समुपपादितः ततो वलेन बुद्धिं स प्राप्तः परपुरञ्जयः। अजेयः सर्वभूतानां त्वष्ट्रः समुपपादितः ततो वलेन वृद्धिं स प्राप्तः परपुरञ्जयः। दुःसाध्योऽसौ सुरः शत्रुर्विना सामप्रतारणं प्रलोभ्य वशमानेयो हन्तव्यस्तु ततः परं। गच्छध्वंसर्षि गन्धर्वा यत्रासौ वल्लवत्तरः सामतस्य प्रयुञ्जध्वं तत एनं विजष्यथ। संगम्य शपथं कृत्वा विश्वस्य समयेन हि मित्रत्वं च समाधाय हन्तव्यः प्रबल रिपुः। अदृश्यः सम्प्रवेक्ष्यामि वज्रमस्य वराधुयम्
अदृश्य संप्रवेक्ष्यामि वज्रमस्य वरायुधम् साहाय्यञ्च करिष्यामि शत्रुस्याहं सुरत्तमः समयञ्च प्रतीक्षध्वं सर्वथैवायुषः क्षये मरणं वा बुधास्तस्य नान्यथा संभविष्यति गच्छध्वमृषिभिः सार्धं गन्धर्वः कपटव्रतः इन्द्रेण सह मित्रत्वं कुरुध्वं वाक्यदानतः यथा स याति विश्वासं तथा कार्यं प्रतारणं गुप्तहंसं प्रवेक्ष्यामि पविंशञ्चादितं दृढं विश्वस्तं मघवा शत्रुं हनिष्यति न चन्यथा विश्वासस्य कृते पापं कृत्वा शत्रुश्च पृष्ठतः मत्सहायोऽथ वज्रेण शातयिष्यति पापिनं न दोषत्र शठे शत्रौ शाठ्यमेव प्रकुर्वतः नान्यथा बलवान् वध्यः शूरधर्मे न जायते वामनं रूपमाधाय मया यं वञ्चितो बलिः कृत्वा च मोहिनी वेषं दैत्यः सर्वेऽपि वञ्चितः भवन्तः सहिता सर्वे देवीं भागवतीं शिवं गच्छध्वं शरणं भावै स्तोत्रमन्त्रै सुरत्तमः साहाय्यं सायोगमाया भवतं संविधस्यति वन्दामहे सदा देवीं सात्विकीं प्रकृतिं परां सिद्धिदं कामदं गम्यं दुरामापकृतात्मभिः इन्द्रोऽपि तं समारध्य हनिष्यति रिपुंरणे मोहिनी सा महामाया मोहिष्यति दानवं मोहितो मायया वृत्रः सुख सद्य भविष्यति प्रसन्नायं परम्बायं सर्वं सद्यं भविष्यति नो चिन्मनोरथावप्तिर्न कस्यापि भविष्यति अन्तर्यामी स्वरूपा सा सर्वकारणकारणा तस्मात्तं विश्वजननीं प्रकृतिं परमद्रितः भजध्वं सात्विकैर्भावै शत्रुनाशय सत्तमः पुरा मायापि संग्रामं कृत्वा परमदारुणं पञ्चवर्षसहस्राणि निहतौ मधुकैटभौ स्तुता माया तदर्थर्त्यं प्रसन्ना प्रकृतिपरा स्तुता माया तदर्थ्यर्थं प्रसन्ना प्रकृतिः परा मोहितौ तौ तदा दैत्यौ छलेन च मया हतौ विप्रलब्धौ महाबाहु दानवौ मदगर्वितौ तथा कुरुध्वं प्रकृतिर्भजनं भवसंयुतः सर्वथा कार्यसिद्धिं सा करिष्यति सुरत्तमः एवं ते दत्तमातयो विष्णुना प्रभविष्णुना जग्नुस्ते मेरुशिखरं मन्दरद्रुममण्डितम् एकान्ते संस्थिता देवः कृत्वा ध्यानं जपं तपः तुष्टुवुर्जगतां धात्रीं सृष्टिसंहारकारिणीं भक्तकामदुघामम्बं संसारक्लेशनाशिनीं देवा उचुः देवी प्रसीद परिपाहि सूरान् प्रतप्तान् त्रासुरेण समरे परिपीडितांश्च देवी प्रसीद परिपाहि सूरान् प्रतप्तान् वृत्रासुरेण समरे परिपीडितांश्च दिनार्तिनाशन परे परमार्थतत्त्वे प्राप्तांस्तदङ्घ्रिकमलं शरणं सदैव त्वं सर्वविश्वजननी परिपालयस्मान् पुत्रानिवातिपतिना रिपुसङ्कटेऽस्मिन् मातर्न तेऽस्त्यविदितं भुवनत्रयेऽपि कस्मादुपेक्षसि सुरान् सूरप्रतप्तान् त्रैलक् क्यमेतदखिलं विहितं त्वैव ब्रह्मा हरिः पशुपतिस्तुव वासनोत्थः कुर्वन्ति कार्यमखिलं श्ववासानाते ते भ्रूभङ्गचालनवशाद्विहरन्ति कामम्
माता सुतान् परिभवत् परिपाति दीनान् रीतिस्त्वैव रचिता प्रकटा पराधान् कस्मान्न पालयसि देवी विना पराध नस्मांस्त्वदङ्घ्रीशरानन् करुणारसब्धे नूनं मदङ्घ्री भजनप्तपदः कीलयिते भक्तिं विहाय विभवे सुखभोगलुब्धः नेमे कटाक्ष विषया इति चिन्न चैषा रीतिः सूते जनन कर्तरी चापि दृष्टा दोषो न नोत्र जननी प्रतिभाति चित्ते यत्ते विहाय भजनं विभवे निमग्नः मोहस्त्वया विरचितः प्रभवत्यसौ नास्तस्मात् स्वभावकरुणे दयसे कथं न पूर्वं त्वया जननी दैत्यपतिर्वलिष्ठो व्यापादित महिषरूपधरः किलाजौ अस्मत्कृते सकललोकभयावहोऽसौ वृत्रं कथं न भयदं विधुनोषि मातः शुम्भस्तथातिवलवाननुज शुम्भम्भस्तौ भ्रातरौ तदनुगा निहता हतौ च शुम्भस्तथातिवलवाननुज निशुम्भस्तौ भ्रातरौ तदनुगा निहता हतौ च वृत्रं तथा जहि खलं प्रबलं दयार्द्रे मत्तं विमहय तथा न भवेद्यथासौ त्वं पालयाद्य विबुधान सुरेन मातः संतापिता नतितरं भयव्यहलंश्च नान्योऽस्ति कोऽपि भुवनेषु सुरार्तिहन्ता यः क्लेशजालमखिलं निदहेत् स्वशक्त्या वृत्रे दया तव यदि कथिता तथापि जह्येन माशु जनदुःखकरं खलं च पापात् समुद्धर भवानी शरै पुनन नो चेत् प्रयश्यति तमो ननु दुष्टबुद्धिः ते प्रापितः सुरवनं विबुधारयो ये हत्वा रणेऽपि विशिखैः कीलपावितास्ते त्राता न किं निरयपात भयदयर्द्रे यच्छत्रवोऽपि न हि किं विनिहंसि वृत्रम् जानीमहे रिपुरसौ तव सेवको न प्रायेण पीडयति नः किल पापबुद्धिः यस्तावकस्त्वीह भवेदमरणसौ किं त्वत्पादपङ्कजरतन्न सुपीडयद्वा कुर्मः कथं जननी पूजनमद्य तेऽम्ब पुष्पादिकं तव विनिर्मितमेव यस्मात् मन्त्रा वयं च सकलं परशक्ति रूपं तस्मद् भवानी चरणे प्रणतः स्म नूनम् धन्यास्त एव मनुजा हि भजन्ति भक्त्या पादम्बुजं तव भवाब्धिजलेषु पोतम् यं योगी नोऽपि मनस सततं स्मरन्ति मोक्षार्थिनो विगत राग विकार मोहः ये यज्ञिकः सकल वेद विदोऽपि नूनं
त्वं संस्मरन्ति सततं कील होम काले स्वाहन्तो तृप्ति जननीं च मखे सुराणां भूयः स्वधं पितृगणस्य च तृप्ति हेतु मेधासि कांतिरसि शांतिरपि प्रसिद्धा बुद्धिस्त्वमेव विशदार्थकरी नराणां सर्वं त्वमेव विभवं भुवनत्रयस्मिन् कृत्वा ददासि भजतं कृपया सदैव व्यास उवाच एवं स्तुताशुरैर्देवी प्रत्यक्षा सभवत्तदा चारुरूपधरा तन्वी सर्वभरण भूषिता पाशंकुशबरा भीति लसद्वाहु चतुष्टया रनत्किंकिनिका जाल रसनावद्ध सत्कटिहे कलकंठीरवाकांतकनत् कंकननूपुरा चंद्रखंड समावद्ध रत्नमौली विराजिता मंदस्मिता रविंदस्य नेत्रत्रय विभूषिता पारिजात प्रसूनच्छ नालवर्ण समप्रभा रक्तांबर परिधान रक्तचंदन चर्चिता प्रसाद सुमुखी देवी करुणा रस सागरा सर्वश्रृंगार वेषढ्य सर्वद्वैतारणी परा सर्वज्ञा सर्वकर्त्री च सर्वधिष्ठान रूपिणी सर्ववेदांत संसिद्ध सच्चिदानंद रूपिणी प्रणे मुस्तं समालोक्य सूरदेवीं पुरस्थितां तनाः प्रणतानं वाक्यं वह कार्यं ब्रुवन्तु मां देवा उचुः मोहवैनं रिपुं वृत्रं देवन्नामति दुःखदं यथा विश्वसते देवं तथा कुरु विमोहितं आयुधे च वलं देहि हतः स्यात् येन वा रिपुः व्यास उवाच तथेत्युक्त्वा भगवती तत्रैवान्तरधीयत स्वानि स्वानि निकेतानि जगुर्देवमुदन्वितः तथेत्युक्त्वा भगवती तत्रैवान्तरधीयत स्वानि स्वानि निकेतानि जगुर्देवमुदन्वितः इति श्रीदेवि भागवते महापुराणे षष्ठस्कन्धे देवी स्तुति वर्णनं नाम पञ्चमध्यायः ॐ यदक्षरं परिभ्रष्टं मात्रहीनं च यद्भवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादात् महेश्वरी ॐ।